दृष्टिपातं वक्त्रच्छायां शशिनिशिखिनां बर्हभारेषु केशान् उत्पश्यामि प्रतनुषु नदीवीचिशुभ्रूविलासान् हन्तैकस्थं क्वचिदपि न ते चण्डिसादृश्यमस्ति। महोदय चण्डी इत्युक्ते देवी दुर्गा अपि अस्ति। दुर्गा अपि कोपना खलु। चण्डी इत्युक्ते कोपवती इत्यर्थः। दुर्गा माता अपि कोपवती कोपना वर्तते। तत्र शब्दप्रयोगाः द्वेधा भवन्ति। रूढ्या तत्र चण्डी नाम तत्र मातुः नाम रूढी। अत्र रूढ्यर्थे न प्रयोगः, अत्र योगार्थे प्रयोगः नाम कोपना इत्यर्थः। किमर्थं कोपः इत्युक्ते भवदीय सादृश्यम् अन्यत्रापि वर्तते इति कथनेन सा कदाचित् कुपिता भवेत्, यतोहि स्वभावसिद्धं। सर्वदा स्त्रीणां सकाशे इदमेव वक्तव्यं, भवती एव सुन्दरी वर्तते, अन्या या कापि एवं नास्ति, तदानीमेव तुष्टा भवन्ति। तर्हि भवन्तु तथैव करिष्यामः। चण्डी बर्हभारेषु। बर्हो नाम मयूरस्य पिच्छं। तेषु बर्हभारः मयूरस्य विशालं बर्हः वर्तते। बर्हो नाम दट् टेल् आफ् ए मयूर। तत्र केशस्य साम्यं पश्यामि, केशपाशस्य साम्यं तत्र पश्यामि इति कथयति। एकैकस्मिन् जागतिकपदार्थे ये जगति विद्यमानेषु एकैकस्मिन् पदार्थे भवत्याः सौन्दर्यस्य एकैकम् अंशमहं पश्यामि, परन्तु समग्रतया भवत्याः औपम्यं कुत्रापि प्रपञ्चे न पश्यामि, तेन खिन्नो भवामि इति स्वकीयं मनसः क्लेशं प्रतिपादयामः। अवगतं खलु? इतः परमपि एषोऽपि श्लोकः महान् वर्तते। त्वामालिख्य प्रणयकुपितां धातुरागैः शिलायाम् आत्मानन्ते चरणपतितं यावदिच्छामि कर्तुम् आश्रयैस्तावन्मुहुर्भजितैर्दृष्टिरारुप्यते मे क्रूरस्तस्मिन्नपि न सहते सङ्गमं नौ कृतान्तः। बहु उत्तम श्लोकः। त्वाम् आलिख्य प्रणयकुपितां धातुरागैः शिलायां। प्रथम श्लोके सादृश्य दर्शनम् एकः विनोदोपायः सः वर्णितः। द्वितीयः विनोदोपायः कः? प्रतिकृतिनिर्माणं द्वितीयः विनोदोपायः। अतः प्रतिकृतिनिर्माणस्य उल्लेखं करोति। त्वाम् आलिख्य प्रणयकुपितां धातुरागैः शिलायाम् आत्मानं ते चरणपतितं यावत् इच्छामि कर्तुम् आश्रयैः तावत् मुहुः उपचितैः दृष्टिः आलुप्यते मे क्रूरः तस्मिन् अपि न सहते संगमं नौ कृतान्तः। तत्र किं वदति? त्वाम् आलिख्य प्रणयकुपितां धातुरागैः शिलायाम्। इदानीं सः रामगिरि आश्रमे वर्तते। तस्य कृते तत् आर्टिस्ट् स्टूडियो मध्ये यानि उपकरणानि सन्ति तानि सर्वाणि न सन्ति। ड्राइंग बोर्ड, ड्राइंग स्टैंड इत्यादिकं सर्वं नास्ति। अतः एकस्यां शिलायां विशालायां शिलायां धातुरागैः पेंट कर्तुं वर्णाः न सन्ति। स तु क्वचित् अरण्ये वर्तते चित्रकूटे। धातवः भवन्ति खलु अरण्ये, गैरिकादिधातवो भवन्ति। विविधवर्णयुक्ताः मृत्तिकाः पुष्पपरागाः इत्यादयो भवन्ति। गैरिकादिधातवः इति कथयन्ति। गैरिकधातुः रक्तवर्णो भवति, अन्यः कश्चन पीतवर्णो भवति। एवम् एवम् अरण्येषु प्राप्यन्ते। तैः तान् धातुरागान् परितः उपलभ्यमानान् संगृह्य मनोविनोदनार्थम् एकस्यां शिलायां भवत्याः चित्रणमहं धातुरागाणां तत् धातुभिः
भवत्याः चित्रम् अहं लिखितवान् तत्र पोज् किमस्ति कीदृश पोज् स्वीकृतवान् शाकुन्तले अन्यदेकं वर्तते शाकुन्तले अन्यदेकमस्ति षष्ठाङ्के मधुकर वृत्तान्तस्य चित्रणं करोति दुष्यन्तः शाकुन्तलम् अधीतं खलु षष्ठाङ्के मधुकरेण भीता या प्रथमं शकुन्तला तथैव खलु तेन दृष्टा प्रथमदर्शनं शकुन्तलायाः मधुकरेण पीडिता भीता चैव खलु दुष्यन्तेन दृष्टा तदेव चित्रयति षष्ठाङ्के मनोविनोदार्थम् अत्र प्रणयकुपिता प्रणयार्थं कुपिता इत्युक्ते स्त्रीणां विशेष सौन्दर्यम् अधिकतरम् अधिकतमं भवति यदा ईषत्ताः कुपिताः भवन्ति ईषत् कुपिता भवन्ति चेत् तेषां मुखसौन्दर्यं वर्धते परन्तु स कोपः महान् न भवेत् महान् भवति चेत् काठिन्यमस्ति अपि च प्रणयार्थं यदा कुपिता भवन्ति तदानीम् इतोपि वैशिष्ट्यं वर्तते कोपस्य हेतौ सती कुपिता यदा भवन्ति तदानीमपि किञ्चित् सौन्दर्यं वर्धते परन्तु वस्तुतः कोपस्य हेतोः अभावे प्रणयार्थमपि ते कुपिताः भवन्ति नायकं वशीकर्तुं विविध उपायाः भवन्ति तत्र एषो कश्चन तेषाम् उपायः अतः तादृशस्थितौ तेषां सौन्दर्यम् अधिकतरमिति कवयः वर्णयन्ति अहं न जानामि मम शिरसि किमपि न करणीयं कवयः वर्णयन्ति अतः या सा प्रणयकुपिता नायिका आसीत् सा मुद्रा तस्य हृदये बहुकालं यावत् निविष्टा वर्तते प्रत्येकं नायकस्य स्वनायिकायाः काश्चन मुद्राः स्थिराः भवन्ति हृदये अस्य हृदये प्रणयकुपितायाः यक्षिण्याः मुद्रा स्थिरा वर्तते तामेव मुद्रां एषः धातुरागैः शिलायां लिखितवान् शिलायां धातुरागैः प्रणयकुपितां त्वामालिख्य प्रणयार्थं कुपितां प्रणयकुपितां स्नेहेन कुपितां कोपः वास्तवो न स्नेहेन कुपिता कोपः यः वर्तते तादृशीं त्वाम् आलिख्य यदा नायिका कुपिता भवति तर्हि नायकेन किं करणीयम् तदपि अवगन्तव्यं वर्तते विशेषेण अवगन्तव्यं वर्तते तत्रापि पञ्चषड् अवस्थाः कीर्तिताः तत्र वर्तते अलङ्कारशास्त्रे तत्रापि सप्तावस्थाः वर्तन्ते प्रथमं नानायित वक्तव्यम् अनन्तरम् इदं वक्तव्यम् अन्तिमतया पादयोः पतनं करणीयम् पादपतनं सर्वान्तिम उपायः प्रणयकुपितां नायिकां पुनः वशीकर्तुं पादपतनं विहितं वर्तते श्रीकृष्ण भगवान् अपि कृतवान् पादताडनमपि अनुभूतवान् पतितवान् एव न पादताडनमपि अनुभूतवान् वर्तते अत एव खलु लीलाः कृष्णस्य विचित्राः भवन्ति अतः पादपतनं विहितम् अतः इदानीम् एषः किमिच्छति स्म तस्याः चित्रं समया समाप्य स्वकीयं चित्रं पादे पतितमिव आत्मनश्चित्रं कर्तुम् इष्टवान् आत्मानं ते चरणपतितं ते तव चरणपतितं चरणयोः पतितं चरणपतितं सप्तमी तत्पुरुषसमासः चरणयोः पतितमिव आत्मानं चित्रयितुं यावदिच्छामि कर्तुम् इष्टवान् तावदेव कर्तुं न शक्तः परन्तु इष्टवान् यावदिच्छामि यावदिच्छामि नाम यावता कालेन इच्छामकरवम् तावता कालेन अस्रैस्तावन्मुहुरुपचितैः नेत्रयोः जल बाष्पकणाः अधिकतया मुहुः भूयो भूयः उपचिताः आसन् उपचयो नाम वृद्धिः अपचयो नाम ह्रासः उपचयः अपचयः अपचयो नाम कृशता उपचयो नाम वृद्धिः अस्रैः मुहुरुपचितैः मुहुः भूयो भूयः उपचितैः वृद्धिं गतैः अस्रैः जलबिन्दुभिः नेत्रबाष्पैः दृष्टिः आलुप्यते मे मम दृष्टिरेव लुप्यते यदा वर्णलेखनार्थं दृष्टिरपेक्षिता दृष्टौ नेत्रयोः निरन्तर जलप्रवाहो भवति चेत् दृष्टिः द्रष्टुं न शक्यते अतः तस्याः सन्दर्शनमात्रेण
पूर्वं येष कदाचित् किमपि अपराधं कृतवान् स्यात् अतः तत् स्मरणेन सा यदा कुपिता वर्तते तदानीं पादपतनविषये यदा स्मरणमेव जातं तं पूर्वसम्पन्नं तद्वृत्तान्तं विभाव्यैव मनसि दुःखस्य आधिक्यं जातम् आधिक्यकारणात् निरन्तरम् अश्रुप्रवाहः नेत्रयोः अभवत् अश्रुप्रवाहकारणात् आत्मनश्चित्रं तत्र लेखितुमेव न शक्तः ब्लर्ड विजन अश्रैः मुहुः उपचितैः मुहुः भूयो भूयः उपचितैः वृद्धिङ्गतैः अश्रैः जलबिन्दु नेत्रबिन्दुभिः दृष्टिः मे मे मम दृष्टिः दर्शनं वीक्षणम् आलुप्यते नष्टं भवति अतः बहुवारं प्रयत्नम् अकरवम् आत्मनश्चित्रं कर्तुं बहुवारं विफलो जातः तत्र अनन्तरं कथयति क्रूरः विधिः सः क्रूरः विधिः एतावान् क्रूरो वर्तते तस्मिन्नपि चित्रे अपि नौ आवयोः संगमं न सहते न केवलं भौतिकतया आवयोः संगमं न सहते विधिः इत्येव न यतोहि अहं मम चित्रमपि पूरयामि चेत् मदीयं चित्रमपि तत्र पूरयामि चेत् आवयोर्द्वयोः एट्लीस्ट् चित्रे वा संगमः भवितुमर्हति स्म एतदपि सः क्रूरः विधिः न सहते अतः मम चित्रमहं लेखितुमेव असमर्थो जातः तर्हि तत्र भवत्याः चित्रं कथं लिखितवान् इत्युक्ते तत्र भवत्याः दर्शने अस्य उत्सुकता वर्तते खलु किमर्थं बाष्पाणि तदा नागतानि मनोवैज्ञानिकदृष्ट्या अपि कालिदासम् अवगच्छन्तु यावत्पर्यन्तं नायिका चित्रनिर्माणम् अकरोत् तावत्पर्यन्तं बाष्पाणि न जातानि कुतः नायिका सन्दर्शन उत्सुकता वर्तते तेन कारणेन उत्सुकता कारणेन दुःखं न जातम् इच्छा वर्तते दिदृक्षा वर्तते तेन कारणेन तस्याः चित्रं तु पूर्णं जातं यदा तस्याः चित्रं पूर्णं जातं स्वकीय चित्रकरण समये वियोग दुःखस्य आधिक्यं जातम् अतः स्वकीय चित्रणं कर्तुं न शक्तं तर्हि वदति भगवतः भगवान् एतावत् विधिः एतावत् दूरं क्रूरो वर्तते यत् भौतिकतया न भवतु नाम संगमम् आवयोः परन्तु चित्रेपि आवयोः संगमं न सहते क्रूरः तस्मिन् अपि अपि शब्दे ध्वन्यालोके आनन्दवर्धनः कथयति एक वर्णेन अक्षरेण अक्षर एकदेशेनापि व्यञ्जना भवति इति बहु विस्तरेण तृतीयोद्योतेषु अद्भुतं लिखति ध्वन्यालोकग्रन्थः पठनीयो वर्तते आनन्दवर्धनस्य तत्र इदमेव वर्तते अपि इति केवलम् अपि शब्दः अत्र श्लोके नास्ति चेत् श्लोके आत्मा एव नास्ति केवलम् अपि शब्द कारणेन एतावत् सौन्दर्यं वर्तते क्रूरस्तस्मिन् तस्मिन्नपि चित्रे अपि नौ आवयोः संगमं संयोगं क्रूरः कृतान्तः क्रूरः विधिः न सहते न tolerates he doesn't tolerate our union even in the picture lest in physical form okay त्वामादित्य प्रणय कुपितां धातुरागैः शिलायाम् आत्मानं ते चरणपतितं यावदिच्छामि कर्तुम् अस्रैस्तावन् मुहुरुपजितैर्दृष्टिरालुप्यते मे क्रूरस्तस्मिन्नपि न सहते संगमन्नो कृतान्तः कोऽपि क्लेशः नास्ति खलु मुहुः इत्युक्ते अधिकं मुहुः इत्युक्ते अधिकं मुहुः इत्युक्ते भूयो भूयः अधिकं कृतान्तः नाम विधि कृतान्तः नाम विधि कृतान्तः विधि विधि फेट कृतमन्तं करोति हाँ गंभीरः श्लोकः अत्र वस्तुतः इदानीं कक्षायां न भावनादृष्ट्या स्वयं पठन्ति यदा
नेत्रयोः जलबिन्दवाय विश्वतो मुखम् अपि दृश्यते। बहु एष श्लोकः बहु रोदयति क्रूरस्तस्मिन् अपि न सहते सङ्गमन्नौ कृतान्तः इत्यनेन विरहस्य अवस्था उत्कटावस्थां सः ध्वनयति। यू कैन इमेजिन his pain of separation. I mean, he has compromised not to be in union physically, but even in the film he could not get that benefit of being united with her lover. That's moving point. श्लोके यद् दृश्यते पुनः वक्तुं न शक्यते। न शक्यते भावना प्रपद्यते न भावनात्मकं काव्यं वस्तुतः मया पूर्वमेव प्रतिज्ञायते मेघसन्देशः कक्षायां न अध्यापनीयः न अध्येतव्यः संस्कृतभाषायाम् अधिकारं प्राप्य सम्यक् रूपेण संस्कृतभाषां वशीकृत्य स्वयमध्येयो ग्रन्थः स्वयमेव इदमपि तथैव कादम्बरी अपि तथैव कादम्बरी अपि अतीव विलक्षणा वर्तते बहु सुन्दरं बहु मूविङ्ग् भवति कादम्बरी अपि च शाकुन्तलमपि परन्तु मेघसन्देशे भावनाधिक्यं वर्तते इदानीं स्वप्नदर्शनं तृतीयः विनोदोपायः कः स्वप्नदर्शनं मामाकाशप्रणिहितभुजं निर्दयाश्लेषहेतोः लब्धायास्ते कथमपि मया स्वप्नसन्दर्शनेषु पश्यन्तीनां न खलु बहुशो न स्थली देवतानां मुक्तास्थूलास्तरुकिसलयेष्वश्रुलेशाः पतन्ति माम् आकाशप्रणिहितभुजं माम् आकाशप्रणिहितभुजं निर्दयाश्लेषहेतोः लब्धायाः ते कथमपि मया स्वप्नसन्दर्शनेषु पश्यन्तीनां न खलु बहुशः न स्थली देवतानां मुक्तास्थूलाः तरुकिसलयेषु अश्रुलेशाः पतन्ति। किं वदति स्वप्नसन्दर्शनेषु कथमपि स्वप्नसन्दर्शनेषु मया लब्धायाः ते कथमपि इत्युक्ते वियोगवतां पुरुषाणां निद्रा सुलभा नास्ति निद्रायाः अभावे स्वप्नोऽपि सुलभो नास्ति अतः कथमपि महता क्लेशेन 5-6 दिवसानन्तरं शरीरधर्मरूपेण यदा निद्रा आयाति निद्रां बहुदूरं व्याक्षेप्तुं न शक्नुमः भोजनं वा व्याक्षेप्तुं शक्नुमः निद्रा तु यदा कदाचित् 10 निमेषपर्यन्तम् आत्मानं शरीरं वशीकरोत्येव वन नाइट आउट करोति चेत् द्वितीय नाइट आउट कर्तुं न प्रभवति निद्रायाः स्वभावः अतः तथा शरीरधर्मरूपेण यदा कदाचित् बहुकालानन्तरं निद्रा आगता चेदपि तस्यां निद्रायां यदा कदाचित् भवत्याः स्वप्नसन्दर्शनं जातं चेदपि इदमपि कष्टम् इदमपि भूयो भूयः न भवति बहु कष्टेन भवति तथा कष्टेन यदा इदं जातं तस्मिन् समये कथमपि महता कष्टेन मया स्वप्नसन्दर्शनेषु लब्धायाः स्वप्ने सन्दर्शनं यदस्ति तत्र भवती यदा लब्धा वर्तते कदा कदाचित् भवती स्वप्ने आयाति तदानीं ते तव तादृश्याः भवत्याः निर्दय आश्लेष हेतोः दयारहित आश्लेषः नाम गाढाश्लेषः इत्यर्थः आश्लेषकरणे दया न भवेत् तर्हि गाढता न भवति अतः निर्दय आश्लेष हेतोः गाढालिङ्गन हेतोः माम् आकाशप्रणिहितभुजम् एवं भुजद्वयमपि साचीकरोति कुत्र सा तु स्वप्ने वर्तते साक्षात् तु नास्ति खलु अतः अस्य निद्रावस्थायामेव भुजद्वयम् आकाशं प्रति गतम् अग्रे दृश्यते खलु नायिका ताम् आलिङ्गितुं एवं गच्छति अत्र नायिका नास्ति तथापि हस्तयोः साचीकरणं सम्पन्नं निद्रायामपि तादृश दुस्थितिं दृष्ट्वा पश्यन्तीनां तादृश क्लेशकरं
सन्निवेशं दृष्ट्वा काः स्थली देवतानाम् अत्र काः सन्ति परितः कोऽपि नास्ति एकाकी वर्तते अरण्ये अतः अरण्यदेवताः स्थलदेवताः याः सन्ति वनदेवताः भवन्ति खलु वनेषु वनदेवताः भवन्ति तासां वनदेवतानां बहुशः भूयो भूयः मुक्तास्थूलाः मुक्ताः इव स्थूलस्थूलाः अश्रुलेशाः अश्रुबिन्दवः तरुकिसलयेषु पतन्ति यदा माम् एवम् उन्मत्तावस्थायां स्वप्ने लब्धां भवतीम् आलिङ्गितुं शून्याकाशे हस्तप्रसारणं करोमि इमां मदीयां दीनाम् अवस्थां दृष्ट्वा न केवलम् इतर मनस्विनां मनांसि द्रवीभवन्ति अपि तु तरुलतादीनामपि मनांसि द्रवीभवन्ति वनदेवतानामपि मनांसि द्रवीभूत्वा तासां वनदेवतानां नेत्रेभ्यः अश्रुपातः पतति यत् तत् किसलयेषु मुक्ताबिन्दुरूपेण परिदृश्यमानं वर्तते इति कथयति प्रातःकाले तरुकिसलयेषु वृक्षस्य किसलयेषु हिमबिन्दवः भवन्ति खलु तेषु सहजसिद्धेषु हिमबिन्दुषु वनदेवतानाम् अश्रुबिन्दु आरोपणम् उत्प्रेक्षणं करोति वनदेवताः किमर्थं रुदन्ति इत्युक्ते मदीयां दीनावस्थां दृष्ट्वा ताः एवं रुदन्ति इति कथयति तत्र नैद्वयं वर्तते नैद्वयं नाम स्थलीदेवतानां तरुकिसलयेषु तरूणां किसलयेषु किसलयः नाम पल्लवः तरूणां वृक्षाणां किसलयेषु पल्लवेषु अश्रुलेशाः अश्रूणां मुक्तास्थूलाः यद्यपि लेशाः तथापि बृहत् बृहदाकाराः भवन्ति मुक्ताः इव स्थूलाः उपमितसमासः मुक्ताः इव स्थूलाः मुक्तास्थूलाः उपमान पूर्वपद कर्मधारय समासः उपमितसमासः मुक्ताः इव स्थूलाः अश्रुलेशाः वृक्षाणां पल्लवेषु पतन्ति नूनं पतन्ति न पतन्ति इति न पतन्ति इति न इत्युक्ते अवश्यं पतन्ति इत्यर्थः तत्र विधेः दार्ढ्यं सम्पादयितुं डबल नैव प्रयुज्यते डबल नेगेटिव मेक्स ए स्ट्रांगर पॉजिटिव अतः तथा अस्याम् अवस्थायां यं कमपि पश्यामः अस्माकमपि नेत्रयोः अश्रूणि पतन्ति माम् आकाशप्रणिहितभुजम् आकाशो नाम शून्यं शून्ये प्रणिहितौ भुजौ यस्य सः शून्यप्रणिहितभुजः तम् आकाशप्रणिहितभुजं प्रणिहितं नाम साचीकृतं भवती प्राप्तवती इति चिन्तयित्वा शून्याकाशे यदा अहं बाहुप्रसरणं करोमि तां दीनावस्थां दृष्ट्वा वनदेवताः अपि द्रवीभूताः सत्यः रोदनं कुर्वन्ति तदानीं ये अश्रुबिन्दवः अपतन् ते एव तरूणां किसलयेषु हिमबिन्दुरूपेण सन्दृश्यन्ते इति कथयति sympathetic theory sympathetic theory the entire situation around me context around me entire all the objects around me even though I am all alone are in compassion with me seeing my pitiable condition iti reporting karoti katham vartate न ज्ञायते मुक्तास्थूल इत्युक्ते मुक्तास्थूल मुक्ताः इव स्थूलाः स्थूल नाम big enough स्थूला सूक्ष्म स्थूला into सूक्ष्म सूक्ष्म means minute स्थूला means opposite considerably big मुक्ताः नाम pearls इव प्रायः अश्रुबिन्दूनां मुक्ताबिन्दुभिः सह औपम्यं वर्णयन्ति कवयः The great point I told you today, just to extend it in your mind. This Indian genius mind was able to see the similarity of
worldly objects, and the descriptions based on that is something unique in Indian literature. It's not there in any other literature. I read a little bit of Victorian English and all that. It's not there. It's not. अश्रुधारण समाधिः विध्वन्यते बहुषु. अत्रापि अस्मिन्नपि श्लोके बहु व्याख्यानं किञ्चित् गम्भीरमेव वर्तते. तत्र किं कथयति, कदा कदाचित् व्याख्यातारः अपेक्षितमर्थम् अनपेक्षितमर्थमपि कथयन्ति. तरुकिसलयेषु बिन्दवः दृश्यन्ते इति वर्णितं खलु. तरूणां पल्लवेषु हिमबिन्दवः दृश्यन्ते. स्वभावसिद्धमिदं. प्रातःकाले वृक्षा पल्लवेषु हिमबिन्दूनां दर्शनं न पश्यामः. तदेव वर्णितमत्र. तत्र मल्लिनाथः कथयति क्षितौ न पतन्ति इति, क्षितौ पतनं न वर्णितम् इति कथयति. कुतः क्षितौ पतनं न कथितम् इत्युक्ते महात्मगुरुदेवानाम् अश्रुपातः क्षितौ यदि देशभ्रंशो महद्दुःखं मरणञ्च भवेत् ध्रुवम् इति शास्त्रं वर्तते. देवतानां महात्मनां गुरूणाञ्च अश्रु कदापि भूमौ न पतेत्. पतितं चेत् तस्य देशस्यैव समग्रस्य देशस्य नाशो भवति इति शास्त्रं वर्तते. अतः वनदेवतानाम् अश्रुबिन्दवः तरुकिसलयेषु पतिताः, अधः न पतिताः इति वर्णने औचित्यं वर्तते इति व्याख्याता वदति. कुत्र विद्यमानं धर्मशास्त्रं वा आनीय कुत्र संगमयन्ति एते व्याख्यातारः सर्वज्ञाः. मूविंग एन्सैक्लोपीडियास् ते आसन्. एन्सैक्लोपीडिया अस्माभिः सहस्रं जनानां साहाय्येन लिखित्वा लैब्ररी मध्ये स्थापनीयम् एतेषु दिवसेषु. ते तु चलन्ति एव एन्सैक्लोपीडिया भवन्ति स्म. अस्माकं विलक्षणपद्धतिरासीत्, विद्याध्ययनपद्धतिरासीत्. कुत्रापि भाषा अध्ययने निघण्टूनां कण्ठस्थीकरणं श्रुतं वा दृष्टं वा नास्ति खलु. संस्कृते तु आरम्भ एव अमरा निर्जरा देव. वर्षद्वयं वर्षत्रयं यावत् रटन् आसम्. किं करोमि इति अहं स्वयमेव न जानामि. गुरुः ताडयति अमरा निर्जरा देव, अमरा निर्जरा देव. काण्ड त्रिकाण्डशेषः कण्ठस्थः, शब्दरूपाणि कण्ठस्थानि, धातुरूपाणि कण्ठस्थानि. किमर्थं करोमि न जानामि. परन्तु अद्य कुटुम्बशास्त्री अस्मि तेन कारणेन. इदानीम् अहं तु विस्मृतवान्. एते व्याख्यातारस्तु न विस्मरन्ति. तेषां प्रायः 10-12 निघण्टवः अत्रैव भवन्ति. अत एव तेषां लैब्ररी कुत्र वर्तते, वेब् कुत्र वर्तते सर्च् कर्तुं तत्रैव उपविश्य लिखन्ति. तेषां बुद्धौ एव वर्तते अमरः. अत एव कदा कदाचित् एवम् उल्लिखिताः अंशाः तत्तद् ग्रन्थेषु नोपलभ्यन्ते. तत्र कारणमपि जनियन् कारणमेव. ते स्वकीय बुद्धिस्मृतौ संस्थाप्य लिखन्तः आसन्. क्वचित् भ्रमप्रमादात् किमपि रिसर्चर्स् तदेव गृह्णन्ति इति एकम्. अथवा तैर्दृष्टपत्र ताळग्रन्थेषु तद् सः श्लोकः भवितुमर्हति. अनन्तर इदानीम् अस्मद्हस्ते यः ताळपत्रग्रन्थः आगतः तत्र सपाठः न भवितुमर्हति इत्यादि कारणान्यपि तत्र सन्ति. परन्तु मूविंग एन्सैक्लोपीडिया शङ्करभगवत्पादः भाष्यलेखनसमये कियत् रेफरेन्सेस् यच्छन्ति. कुतश्चित् रेफरेन्सेस् यच्छन्ति. उपनिषद् महाभारतं न केवलं विवेकानन्द. अस्माकं काले विवेकानन्दस्य समग्र साहित्यं पठन्तु. हाउ ही कोट्स फ्रॉम धर्मशास्त्र, ही कोट्स फ्रॉम उपनिषद्स, ही कोट्स फ्रॉम पुराणास, ही कोट्स. वेयर फ्रॉम ही इज कोटिंग? He lived only for 40 years. Where from he is quoting? Memorization. सर्वं बुद्धौ स्थापनम् इति यः प्रकारः भारतीयाः जानन्ति स्म. तेन कारणेन एतत् सामर्थ्यम् आगतम्. इदानीम् अस्माकं शिक्षणपद्धतौ उपनेत्रम् आयाति. एषा पद्धतिरेव अस्माभिः इच्छापूर्वकं परित्यक्ता. वयं परतन्त्राः भवामः, अधिकाधिकं परतन्त्राः भवामः. गुणः उभयत्र वर्तते. तत्रैव गुणः अत्र गुणो नास्ति इति नाहं कथयामि. भेदं दर्शयामि. अस्माकम् इदानीं शिक्षणपद्धतेः प्रकारः भिन्नः, तेषां शिक्षणपद्धतेः प्रकारः भिन्नः.
सूत्रवाङ्मयं सर्वम् एतदर्थमेव आगतम् यतः सूत्रं स्मृत्वा समग्रसूत्रार्थः न रटयितव्यः सूत्रार्थं बुद्धौ स्थापयन्ति सूत्रं तु जिह्वाग्रे स्थापयन्ति सूत्रं जिह्वाग्रे स्थापयन्ति चेत् सूत्रार्थः बुद्धौ आयाति समग्रग्रन्थानां रटना बुद्धौ स्थापनापेक्षया तेषु दिवसेषु लैब्ररीस् नासन् लेखन उपायाः नासन् मुद्रणानि नासन् तालपत्रग्रन्थाः नोपलभ्यन्ते तेन कारणेन बुद्धौ स्थापयन्ति बुद्धौ स्थापनप्रकारः कः अदे आद् गुणः सूत्रम् अक्षरत्रयमेव बुद्धौ वर्तते परन्तु वृत्तिं पश्यति चेत् अवर्णादचिपरे गुणः एकादेशः स्यात् पुनः तस्य उदाहरणानि परन्तु इदं ट्यागिंग नाम बुद्धेः ट्यागिंग इदानीं कंप्यूटर जनाः ट्यागिंग कुर्वन्ति खलु भवन्तः इदमेव ट्यागिंग एव सूत्राणि सर्वाणि ट्यागिंग टेक्निक् वर्तते एतत् सूत्रं ट्याग् इव स्वीकृत्य बुद्धौ स्थापयतु तत् ट्याग् द्वारा वन मोर विंडो विल ओपन फॉर यू तत्र समग्रं वर्तते अवर्णादचिपरे एकादेशः स्यात् गंगोदकं सर्वं दिस् इस् नथिंग बट ट्यागिंग इदानीं वयम् अवगच्छामः एतस्य माहात्म्यं यतः ट्यागिंग इदानीं जानीमः एतादृश प्रक्रियाभिः मेधसः वैलक्षण्यं मेधसः अत्युत्कट स्थितिं प्रापयितुम् एक ट्रेनिंग टेक्नोलॉजी आसीत् भारते अनफॉर्चुनेटली तद्वयं परित्यक्तवन्तः इदानीं परतन्त्रा भवितुमर्हः इच्छामः भारतेपि फ्री कंप्यूटर्स् इच्छामः इति कथयन्ति